ऐङ्कारद्वयमध्यसंस्थितलसद्भूबीजवर्णात्मिकाम् दुष्टारादिजनाक्षिवक्त्रकरपत्सम्भिनीं जृम्भिनीम् लोकान्मोहयन्तीं दृशः च महासादंष्ट्राकरालाकृतिम् वार्तालीं प्रणतोऽस्मि सन्ततमहं घोणिं रथोपस्थिताम्। श्रीगिरिरथमध्यस्तां पोत्रिमुखीं चिद्धनैकसद्रूपाम् हलमुसलायुधहस्तां नौमि श्रीदण्डनायिकहमम्बाम्। वाग्भवभूवागीशी बीजत्रयठार्णवैश्च संयुक्ताम् कवचास्त्रानलजाया यतरूपां नौमि शुद्ध।